अविभक्तं च भूतेषु विभक्तमिव च स्थितम्। भूतभर्तृ च तज्ज्ञेयम् ग्रसिष्णुप्रभविष्णु च। अविभक्तं च भूतेषु विभक्तम् इव च स्थितम्। भूतभर्तृ च तत् ज्ञेयं ग्रसिष्णु प्रभविष्णु च। अविभक्तं च भूतेषु अविभक्तं च भूतेषु विभक्तमिव च स्थितम्। विभक्तमिव च स्थितम्। भूतभर्तृ च तज्ज्ञेयम् भूतभर्तृ च तज्ज्ञेयम् ग्रसिष्णुप्रभविष्णु च। ग्रसिष्णुप्रभविष्णु च। अविभक्तं च भूतेषु विभक्तमिव च स्थितम्। अविभक्तं च भूतेषु विभक्तमिव च स्थितम्। भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णुः प्रभविष्णु च। भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णुः प्रभविष्णु च। अविभक्तं च भूतेषु विभक्तमिव च स्थितम्। भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णुः प्रभविष्णु च। अविभक्तं च भूतेषु विभक्तमिव च स्थितम्। भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णुः प्रभविष्णु च।